ओम श्री परमात्मने नमः. गीताभ्यासे 11-19 अनादिमध्यान्तमनन्तवीर्यम्. अनादिमध्यान्तमनन्तवीर्यं पदच्छेदे अनादिमध्य अन्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पदच्छेदे अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रम् पदच्छेदे पश्यामि त्वां दीप्तहुत अश वक्त्रं स्वतेजसा विश्वमिदं तपन्तं पदच्छेदे स्वतेजसा विश्वम् इदं तपन्तं. वाक्यांशशः विश्लेषण. उद्देश्य विभागे कर्तृपदीयाः, विधेय विभागे कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः. अहम इम्प्लिसिट त्वाम अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं दीप्तहुताशवक्त्रं पश्यामि. इदं विश्वं स्वतेजसा तपन्तं त्वां पश्यामि. अहम. In 1b, tapantam has its own object phrase idam vishwam and the adverbial swatejasa. The phrase in 1b, swatejasa idam vishwam tapantam, is object of pashyami, rather adjective of tvam in 1a. अन्वयशः शब्दाभ्यासः. अहम त्वाम अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं दीप्तहुताशवक्त्रम्. अहम अस्मत् सर्वनाम प्रथमा एकवचनम, त्वाम युष्मत् सर्वनाम द्वितीया एकवचनम. अनादिमध्यान्तम अनादिमध्यान्त विशेषणम, अत्र पुल्लिंगम द्वितीया एकवचनम. न आदिः न मध्यः न अन्तः यस्य सः अनादिमध्यान्तः, having neither beginning nor middle nor end. अनन्तवीर्यम् अनन्तवीर्य विशेषणम्, अत्र पुल्लिंगम द्वितीया एकवचनम. न अन्तः वीर्यः वीर्यस्य यस्य सः अनन्तवीर्यः. वीर्यं valor, वीरस्य इदम् इति वीर्यं. वीर्यं वीर यत्, वीरस्य भावः यत् वा. heroism, prowess, valor. वीर्यावदानेषु कृतामवर्षः. virility, energy, firmness, courage, power, potency. अनन्तबाहुं अनन्तबाहु विशेषणम्, अत्र पुल्लिंगम द्वितीया एकवचनम. न अन्तः बाहूनां यस्य सः अनन्तबाहुः. बाहु having endless arms, endless, innumerable. शशिसूर्यनेत्रं शशिसूर्यनेत्र विशेषणम्, अत्र पुल्लिंगम द्वितीया एकवचनम. शशि च सूर्यः च नेत्रे यस्य सः शशिसूर्यनेत्रः. शशि शशिन् विशेषणम्, अत्र पुल्लिंगम प्रथमा एकवचनम. शशः अस्य अस्ति इति शशिन्. दीप्तहुताशवक्त्रं दीप्तहुताशवक्त्र विशेषणम्, अत्र पुल्लिंगम द्वितीया एकवचनम. हुतम् अश्नुते यः सः हुताशः यज्ञाग्निः. दीप्तः हुताशः एव वक्त्रं यस्य सः दीप्तहुताशवक्त्रः. हुतं हु धातोः क्तविशेषणं हुत, अत्र नपुंसकलिंगम द्वितीया एकवचनम. हुत past participle. हु क्त, offered as an oblation to fire, burnt as a sacrificial offering. हुतंच दत्तंच तथैव तिष्ठति. This is from Karnabhar. One to whom an oblation is offered. Huta. Okay. Hutam, an oblation offering, an oblation of fire. Ashaha, hutashaha, fire. Ashanaha, fire. Hutashanaha. Ashnute,
अश् धातोः लटि प्रथमपुरुषः एकवचनम् अश् पंचमगणीयः आत्मनेपदी अश्नुते आनशे आशिष्ट आष्ट आशिता आष्टा अशिष्यते अक्षते different forms are given. To pervade, fill, completely, penetrate, to reach, different meaning, to become master of, to get, gain, obtain, enjoy, experience, different meanings. Okay. दीप्तः दीप धातोः क्त विशेषणं दीप्त अत्र पुल्लिङ्गं प्रथमा एकवचनं दीप चतुर्थगणीयः आत्मनेपदी दीप्यते दीप्त frequentative देदीप्यते to shine blaze figuratively also तरुणीस्तन एव दीप्यते मणिहारावलय रामणीयकम् सोऽयमग्निः परेण मृत्युमतिक्रान्तो दीप्यते दिस इज फ्रॉम बृहदारण्यकोपनिषद यथा यथा चयं चपला दीप्यते to glow be inflamed or excited increased figurative also वक्त्रम वक्त्र नपुंसकलिंगम प्रथमा एकवचनम वक्त्रम वक्त्यानेन वच करणे स्ट्रन उणादि द माउथ द फेस स्वतेजसा इदं विश्वं तपन्तम स्वतेजसा स्वतेजस नपुंसकलिंगम तृतीया एकवचनम स्वस्य तेजः इति स्वदेशस् स्वतेजस षष्ठी तत्पुरुषः तेजस नॉइटर तिज भावे करुणादय असुन sharpness the sharp edge of a knife etc the point or top of a flame heat glow glare luster light brilliance splendor the bright appearance of the human body or beauty fire of energy different meanings in different contexts इदं सर्वनाम अत्र नपुंसकलिंगं द्वितीया एकवचनं विश्वं विश्व वर्ल्ड यूनिवर्स नपुंसकलिंगं द्वितीया एकवचनं तपन्तं तप धातोः शत्रुविशेषणं तपत् अत्र पुल्लिंगं द्वितीया एकवचनं तप प्रथमगणीयः परस्मैपदी रेर्य आत्मनेपदी सो चतुर्थगणीयः परस्मैपदी also so when प्रथमगणीयः तपति when चतुर्थगणः गणीयः तप्यति तप्त intransitively used to shine blaze so intransitive when intransitively used to shine blaze tapas tapati dharmashu to be hot or warm give out heat to suffer pain to mortify the body and when transitively used to make hot so idam vishwam tapantam to heat warm pashyamitvam deepta hutasha vaktram swatejasa vishwamidam same shloka has been quoted pashyami drush dhatoh lati uttam purushah ekvachanam drush दृश्य प्रेक्षणे टू सी टू लुक भ्वादि प्रथमगणीयः परस्मैपदी सकर्मकः अनिट् अन्वयार्थः ओवरऑल मीनिंग अहं त्वाम् अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं दीप्तहुताशवक्त्रं स्वतेजसा इदं विश्वं तपन्तं पश्यामि I see thee without beginning middle or end anadi madhyanta infinite in power ananta viryam of endless arms ananta bahum the sun and the moon being thy eyes shashi surya netram the burning fire thy mouth deepta hutasha vaktram heating the whole universe with thy radiance swatejasa idam vishwam tapantam pashyami I see छंदो विश्लेषण अनादि मध्यांतमनंत वीर्यम एकादश अक्षराणि अनादि एका द्वे एका मध्यांत द्वे द्वे एका मनंत एका
द्वे एका वीर्यं द्वे द्वे मात्राः जतज गगगणैः उपेन्द्रवज्रावृत्तम् अनन्तबाहुं शशिसूर्यनेत्रम् एकादश अक्षराणि अनंत एका द्वे एका बाहुं श बाहुं द्वे द्वे श एका शिसूर्य एका द्वे एका नेत्रं द्वे द्वे मात्राः जतज गगगणैः उपेन्द्रवज्रावृत्तम् पश्यामि त्वां दीप्तहुताशवक्त्रम् एकादश अक्षराणि पश्यामि त्वां सो एका द्वे द्वे त्वां दीप्त सो द्वे द्वे एका हुताश एका द्वे एका वक्त्रम सो द्वे द्वे मात्राः सो एका द्वे द्वे यमाता य ताराज त जभान ज ग ग गणैः यतज ग ग गणैः वृत्तम आई कुड नॉट फाइंड द नेम स्वतेजसा विश्वमिदं तपन्तम् एकादश अक्षराणि स्वतेज एका द्वे एका सा विश्व द्वे द्वे एका मिदन्त एका द्वे एका पंतम द्वे द्वे मात्राः जतज गगणैः उपेन्द्रवज्रावृत्तम् because it is a mixture of some unknown वृत्तम in the third pada अस्मिन् एकादशे अध्याये 19तमे श्लोके उपजाति छन्दः नोट्स ऑफ सेल्फ स्टडी स्वाध्याय अनादिमध्यान्तं पश्यामि is the same as न अंतम न मध्यम न पुनस्तवादिम पश्यामि in 11-16 अनंत बाहुम दीप्त हुताशवक्त्रम पश्यामि is the same as अनंत बाहु रवक्त्र नेत्रम पश्यामि 11-16 again दीप्त हुताशवक्त्रम पश्यामि is the same as तेजो राशिम सर्वतो दीप्तिमंतम पश्यामि 11-17 looks like Arjuna is so overwhelmed that he is repeating his own phrases. Shubhamastu.